चतुस्सागर पर्यंत गोब्राह्मण शुभम भवतु वासिष्ठ मैत्र वरुण कौंडिन्यत्रुषय या प्रवरान्वित वशिष्ठ स गोत्र वर्मनो नप्रे चतुस्सागर पर्यंत गोब्राह्मण शुभम भवतु वासिष्ठमैत्रावरुणकौण्डिन्यत्र यजारुषयः प्रवरान्वितवसिष्ठसगोत्रस्या अजमहाराजवर्मनः पौत्राया चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु वासिष्ठमैत्रावरुणकौण्डिन्यत्र यजारुषयप्रवरान्वितवसिष्ठसगोत्रस्या दशरथमहाराजुवर्मणः पुत्राय चतुःसागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु मासिष्ठमैत्रावरणकौण्डिन्यत्रयारुषयप्रवरान्वितवसिष्ठसगोत्रोद्भवाय अखिलाण्डकोटिब्रह्माण्डनायकाय श्रीलक्ष्मे नारायनस्वरूपाय परब्रह्मणे वराया चतु रामचन्द्रपरब्रह्मणवराया चतुःसागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु आङ्गेरसायास्य गौतमत्रयारुषयप्रवरान्वित गौतमसगोत्रस्य ह्रस्वरोममहाराजवर्मणोऽत्रीम् चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु आङ्गि रसायास्य गौतमत्रयारुषयप्रवरान्वितगौतमसगोत्रस्य स्वर्णरोम महाराजुवर्मणः पौत्रीम् चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु आङ्गिरसायाश्च गौतमत्रयारुषयप्रवरान्वितगौतमसगोत्रस्य जनकमहाराजुवर्मणः पुत्रीम् चतुस्सागरपर्यन्तम् गोब्राह्मणेभ्यः शुभम् भवतु नाङ्गे रसायाश्च गौतमत्रया रुषाय प्रवरान्वितगौतमसगोत्रोद्भवाम् श्रीमहालक्ष्मीश्वरूपिणीम् श्री श्रीसीतानाम्नीम् कन्याम्